अथ श्रीशिव अभिषेकमन्त्राः। पयः स्नानम्। ॐ पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तो मह्यं कामधेनुसमुद्भूतं सर्वेषां जीवनं परं पावनं यज्ञहेतुश्च पयः स्नानाय गृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। दधिस्नानम्। ॐ दधिक्राव्णो अकारिखं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगुं खितारिखता पयसस्तु समुद्भूतं मधुराम्लं शशिप्रभं दध्यानीतं मया देव स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। घृतस्नानम्। ॐ घृतं मिमिक्षे घृतमस्य जोनिघृते श्रितो घृतं वस्य धाम अनुक्वधमावह मादयस्व स्वाहा कृतं वृषभवक्षि हव्यं नवनीतसमुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदास्यामि। स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। मधुस्नानम्। ॐ मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुङ्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमा अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। पुष्परेणुसमुत्पन्नं सुस्वादु मधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। शर्करास्नानम्। ॐ अपागुं रसमुद्वयसगुं सूर्ये सन्तगुं समाहितम् अपागुं रसस्य यो रसस्तम्भो गृह्णाम्युतममुपयाम गृहीतो सेन्द्राय त्वाजुष्टं गृह्णाम्येखते योनिरेन्द्राय त्वाजुष्टतमम् इक्षुसारसमुद्भूतां शर्करां पुष्टिदां शुभां मलापहारिकां दिव्यां स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। शर्करास्नानं समर्पयामि। शर्करास्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। पञ्चामृतस्नानम्। ॐ पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरिता पयोदधिघृतं चैव मधु च शर्करान्वितं। पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। गन्धोदकस्नानम्। ॐ अगुंशुनाते अगुंशोः पृच्छतां परुखा परुः गन्धस्ते सोममवतु मदाय रसो अच्युतः मलयाचलसम्भूता चन्दनेन विमिश्रितम् इदं गन्धोदकस्नानं कुङ्कुमाक्तं नुगृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। गङ्गाजलसमं शुद्धोदकस्नानम्। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनाः शेतः शेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रा नभोरूपाः पार्जन्याः। शुद्धं यत्सलिलं दिव्यं गङ्गाजलसमं स्मृतं समर्पितं मया भक्त्या शुद्धस्नानाय गृह्यताम्। भगवते श्री साम्ब सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। महाभिषेकस्नानम्। ॐ नमस्ते रुद्रमन्यव उतोतैखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनोरघोरा पापकाशिने तया नस्तन्वासन्तमया गिरिशन्ताभिचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु मा हि गुंसेः पुरुखं जगत। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुंसोमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्योभिखक। अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचीः परासुव। असौ जस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः। ये चैन गुंरुद्रा अभितो दिक्षुश्रिताः। सहस्रशो वैखा गुंहेड ईमहि। असौ जो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृश्रन्नदृश्रन्नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम्म जाश्च ते हस्त इखवः पराता भगवो वप। विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अखोज इखुधिस्तवारि अस्मिन्निधेहितम्। अवतत्यधनुष्ट्वगुंसहस्राक्षशते खुधे। निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे। उभाभ्यामुतते नमो। बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान्नुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोतैखवे नमः। बाहुभ्यामुत ते नमः। जाते रुद्रशिवा तनोरघोरा पापकाशिने तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु मा हि गुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि जथा नः सर्वमिज्जगदयक्ष्मगुंसोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः ये चैन गुंरुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुंहेड ईमहि असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन्नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम्म जाश्च ते हस्त इखवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अखोज इखुधिस्तवारि अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुंसहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान्नुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोतैखवे नमः। बाहुभ्यामुत ते नमः। जाते रुद्रशिवा तनोरघोरा पापकाशिने तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु मा हि गुंसेः। पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः ये चैन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुंहेड ईमहि असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन्नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम्म जाश्च ते हस्त इखवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अखोज इखुधिस्तवारि अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतम न उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान्नुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनोरघोरा पापकाशिने तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु मा हि गुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः ये चैन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुंहेड ईमहि असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन्नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमञ्च धन्वनस्तमुभयो राज्ञोर्जाम्म जाश्च ते हस्त इखवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अखोज इखुधिस्तवारि अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतम न उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान्नुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहे। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनोरघोरा पापकाशिने तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामिखुं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रतां कुरु मा हि गुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि जथा नः सर्वमिज्जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योभिखक अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातो धान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः ये चैन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखा गुंहेड ईमहि असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नदृश्रन्नोदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयो राज्ञोर्जाम्म जाश्च ते हस्त इखवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अखोज इखुधिस्तवारि अस्मिन्निधेहितम् अवतत्यधनुष्ट्वगुं सहस्राक्षशते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान्नुद्रभामिनो वधीरेह विखमन्तः सदमित्वा हवामहि। महाभिषेकस्नानं समर्पयामि। महाभिषेकस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि। ॐ शान्तिः शान्तिः शान्तिः।